ओम श्री से श्री ऋषि श्री देवता साक्षा सिद्धिमदरथे पाठे विनियोग गर्गर्ष नमा शिसे गायत्री छंदसेस नमा मुखे यक्षिणेदेवता हृति साक्षा सिद्धि संवृद्धरथे पाठे विन नमः सर्वाङ्गी श्री उन्मत्तभैरव उवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदुर्लभा यक्षिणी नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमाभोभिश्चनं यक्षिणी समजात्म्यादि सिद्धिर्भवति सर्वदा शिरो मे यक्षणे पातु ललाटं यक्षकन्यका मुखं श्रीधनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागम् पिङ्गला पातु धनदा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे कमलालना किरितानी सदा पातु जटेश्वरी विकृतास्या सदा पातु महावज्रप्रिया मम अस्त्राहस्ता पातु नित्यं पृष्ठामुदरदेशका भीरुण्डा देवी हृदयम् पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया धर्मिकागृह्यदे मेशे पादयुग्मं सराङ्गणा शून्याकारे सदा पातु मन्त्रमाता स्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्खलितं तनो प्रान्तरेधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्ता श्मशानके शून्यागारी नदीतीरे महायक्षेशकण्यका सदा मां वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपा क्रोधरूपासदा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणिप्रीतिवम् अस्यापि स्मरणादेव राजत्वं लभये च राद पञ्चवर्षसहत्राणि स्थिरो भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोति महाकवचपाठतः यक्षणीकुलविद्या च सिद्धता अणिमालघिमा प्राप्ति सुखं सिद्धिं फलं लभेदा पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता जपे लक्ष्यमन्त्रा विष्टसिद्धिं लभेऽन्निषे भार्या भवति सा देवी महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा इति श्री बृहद महातंत्रे श्रीमद्दुन्मत भैरवी भैरव संवाद यक्षिणीनायिका कवचं संपूर्ण ओम श्री श्रीयक्षिणी कवचस्या श्रीगर्ग ऋषि अनदक्षिणीदेवता श्री साक्षा सिद्धसमुदरथे पाठी नमः नमाशी गायत्री छन्दसे नमामुखे मामुखे यक्षिणे देवतायै न माहृते साक्षात्सिद्धि संवृद्ध्यरथे पाठे विनियो नमः सर्वाङ्गे श्री उन्मत्तभैरवभुवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदुर्लभ यक्षिणी नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमापोपनिवश्चनम् यक्षिणीसमजात्म्यादि सिद्धिर्भवति सर्वदा शिरो मे यक्षणे पातु ललाटं यक्षकन्यका मुखं श्रीधनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागं पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे इरितानि सदा पातु भुजयगुमं जटेश्वरी विकृतास्या सदा पातु महावज्रप्रिया मम शस्त्राहस्ता पातु नित्यं पृष्ठमुदलदेशका भीरुण्डा देवी हृदयम् पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया धर्मिकागृह्यदे मेषे पादयुग्मं सराङ्गणा शून्यागारे सदा पातु मन्त्रमातास्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्फलितं तनो प्रान्तरेधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्ताश्मशानके शून्यागारे नदीतीरे महायक्षेशकण्यका सदा मां वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदा महा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणि प्रीतिवम् अस्यापि स्मरणादेव राजत्वं लभये च राद भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोदि महाकवचपाठतः यक्षणीकुलविद्या च समाजातितसिद्धता अणिमालघिमा प्राप्ति सुखं सिद्धिं फलं लभेदा पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता जपे लक्षमन्त्रा मिष्टसिद्धिं लभेऽन्निषे भार्या भवति सा देवी महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा इति श्री बृहद महातंत्रे श्रीमद्दुन्मत भैरवी भैरव संवाद यक्षिणीनायिका कवचं संपूर्ण ओम से श्रीयक्षिणी कवचस्या श्रीगर्ग ऋषि अनष्ट छंदा श्रीयक्षिणीदेवता साक्षा पाठे विनियोगः विनियन नमः शिसे गायत्री छन्दसे नमामुखे यक्षिणे देवताये देवतायै साक्षात् सद्ये साक्षात्सिद्धिसंवृद्ध्यरथे पाठे विनियो नमः सर्वाङ्गे श्रीउन्मत्तभैरव उवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदर्लभ यक्षिणे नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमापोपनिवश्चनम् यक्षिणी समजात्म्यादि सिद्धिर्भवेत् सर्वदा शिरो मे यक्षणे पातु ललाटुं यक्षकन्यका मुखं श्रीधनदा धनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागं पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे किरितानि सदा पातु जटेश्वरी विकृतास्या सदा पातु महावज्रप्रिया मम अस्त्राहस्ता पातु नित्यं पृष्ठमुदलदेशका भीरुण्डा मा हृदयं पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया पादयुग्मं सराङ्गणा शून्यागारे सदा पातु स्वरूपिणी निष्कलङ्का सदा पातु खलितं तनो प्रान्तर्ये धनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्ता श्मशानके शून्यागारे नदीतीरे महायक्षेशकण्यका सदा मां वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्ये तु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदापातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवी महायक्षिणि प्रीतिवम् अस्यापि स्मरणा देव राजत्वं लभये च राद पञ्चवर्षसहत्राणि स्थितो भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोति महाकवचपाठतः यक्षणी कुलविद्या च समाजातिथसिद्धता प्राप्ति सुखं सिद्धिं फलं लभेद पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिताजपे लक्षमन्त्रा विष्टसिद्धिं लभेन्निहि भार्या भवति सा देवि महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारण इति श्रीबृहदरतन्त्रे महातन्त्रे श्रीमद्दुन्मतभैरवी भैरवसंवादे यक्षिणीनायिकाकवचं सम्पूर्णा ॐ कवचस्य श्रीगर्ग ऋषि अनछंदा श्रीयक्षिणीदेवता साक्षा सिद्धिमदरथे पाठे विनियो गर्ग ऋषे न शिवसे गायत्री छंदसे न मुखे यक्षिणेदेता नृति साक्षा सिद्धि संवृद्धरथे पाठे विनियो नम श्री उन्मत्तभैरवभुवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदुर्लभा यक्षिणी नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमाभो यक्षिणी यक्षिणे समजात्म्यादि सिद्धिर्भवति सर्वदा शिरो मे यक्षणे पातु ललाटुं यक्षकन्यका मुखं श्रीधनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागम् पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे किरितानी सदा पातु भुजयगुमं जटेश्वरी विकृतास्या सदा पातु महावज्रप्रिया मम अस्त्राहस्ता पातु नित्यं भेरुण्डा भीरुण्डा माकरे देवी हृदयम् पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया धर्मिकागह्यदेशे पादयुग्मं सराङ्गणा शून्यागारे सदा पातु मन्त्रमाता स्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्फलितं प्रान्तरेधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्ता श्मशानके शून्याकारी नदीतीरे महायक्षेशकण्यका सदा मा वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणिप्ररितिवम् अस्यापि स्मरणादेव राजत्वं लभयेचरादा पञ्चवर्षसहत्राणि स्थिरो भवति भूतले वेदज्ञानी सर्वशास्त्र वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोति महाकवचपाठतः यक्षणीकुलविद्या च समाजातिथसिद्धता अणिमालघिमा प्राप्ति सुखं सिद्धिं फलं लभेद पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता च पे लक्ष्यमन्त्रा विष्टसिद्धिं भार्या भवति सा देवी महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा इति श्री बृहदा महातंत्रे श्रीमद्दुन्मत भैरवी भैरव संवाद यक्षिणीनायिका कवचं संपूर्ण ओम से श्रीयक्षिणी कवचस्या श्रीगर्ग ऋषि अनदक्षिणीदेवता श्री साक्षा सिद्धसमुदे पाठे विनियोगः गर्गर्षये नमः नी गायत्री छन्दसे नमामुखे मामुखे यक्षिणे देवतायै न माहृते साक्षात्सिद्धि संवृद्ध्यरथे पाठे विन्यो नमः सर्वाङ्गे श्री उन्मत्तभैरवभुवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदुर्लभ यक्षिणी नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमापोभिवश्चनम् यक्षिणीसमजात्म्यादि सिद्धिर्भवति सर्वदा शिरो मे यक्षणे पातु ललाटं यक्षकन्यका मुखं श्रीधनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशाकं पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे कमलालना किरितानि सदा पातु भुजयगुमं जटेश्वरी विकृतास्या स्या सदा पातु महावज्रप्रिया मम अस्त्राहस्ता पातु नित्यं पृष्ठमुदरदेशका धीरुण्डा मा करीदेवी हृदयं पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया धर्मिकागह्यदेशे पादयुग्मं सराङ्गणा शून्यागारे सदा पातु स्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्खलितं तनो त्रान्तर्नेधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु षड्गं हस्ताश्मशानके शून्यागारे नदीतीरे महायक्षेशकण्यका सदा मां वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणि प्रीतिवम् अस्यापि स्मरणादेव राजत्वं लभये च राद स्थिरो भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोदि महाकवचपाठतः यक्षणीकुलविद्या च समाजातितसिद्धता हणिमालघिमा प्राप्ति सुखं सिद्धिं फलं लभेदा पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता जपे लक्षमन्त्रा मिष्टसिद्धिं लभेऽन्निषे भार्या भवति सा देवी महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा इति श्री बृहद डामरतंत्रे महातंत्रे श्रीमद्दरवी भैरव संवाद यक्षिणीनायिका कवचं संपूर्ण ओम कवचस्य श्री कवचस्या श्रीगर्ग ऋषि अनष्ट छंदा श्रीयक्षिणीदेवता साक्षा सिद्धसमुदे पाठे विनियोगः गर्गर्षये नमः नी गायत्री छन्दसे न मामुखे यक्षिणे देवतायै न माहृते साक्षात्सिद्धे संवृद्ध्यरथे पाठे विनियो नमः सर्वाङ्गे श्री उन्मत्तभैरवभुवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदुर्लभ यक्षिणी नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमापोपनिवश्चनम् यक्षिणी सिद्धिर सिद्धिर्भवेत् सर्वदा शिरो मे यक्षणे पातु ललाटुं यक्षकन्यका मुखं श्रीधनदा धनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागं पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धो पातु गलं मे कमलादना किरितानि सदा पातु भुजयगुमं जटेश्वरी विकृतास्या सदा पातु महावज्रप्रिया मम हस्त्राहस्ता पातु नित्यं पृष्ठामुदरदेशका भीरुण्डा माकरे देवि हृदयं पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया धर्मिकागह्यदेशे पादयुग्मं सराङ्गणा शून्याकारे सदा पातु मन्त्रमाता स्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्खलितं तनोम् प्रान्तर्येधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्तास्मशानिके शून्यागारे नदीतीरे महायक्षेशकण्यका सदा मां वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणि अस्यापि राजत्वं लभये च स्थिरो भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोति महाकवचपाठतः यक्षणीकुलविद्या च समाजातितसिद्धता अणिमालघिमा प्राप्ति सुखं सिद्धिं फलं लभेद पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता जपे लक्षमन्त्रा मिष्टसिद्धिं लभेऽन्निषे भार्या भवति सा देवी पाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा श्रीबृहदा मरतंत्रे महातंत्रे श्रीमद्दुन्मत भैरवी भैरव कवचम यक्षिणीनायिकाचपूर्ण ओम से श्रीयक्षिणी कवचस्या श्रीगर्ग ऋषि अनष्ट छंदा श्रीयक्षिणीदेवता साक्षा विनियोगः गर्गर्षये नमः नी गायत्री छन्दसे नमामुखे यक्षिणी मामुखे यक्षिणे साक्षात् माहते समृद्ध्यर्थे पाठे विनियो नमः सर्वाङ्गे श्री उन्मत्तभैरव उवाच शृणु कल्यामि ममत्वाक्यं कवचं यक्षिणी यक्षिणीनायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धमापोभिनिवश्चनम् यक्षिणी समजात्म्यादि सिद्धिर्भवति सर्वदा शिरो मे यक्षणे पातु ललाटुं यक्षकन्यका मुखं श्रीधनदा धनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागं पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे कमलानना किरीतानि सदा पातु भुजयगुमं जटेश्वरी विकृतास्या स्यात् सदा पातु महावज्रप्रिया मम शस्त्राहस्ता पातु नित्यं पृष्ठामुदरदेशका भीरुण्डा करे देवी हृदयम् पातु सर्वदा अलङ्कारान्विता पातु नितम्बस्थलं दया धर्मिकागृह्य देमेषे पादयुग्मं सराङ्गणा शून्याकारे सदा पातु मन्त्रमाता स्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्फलितं तनो प्रान्तरेधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्ता श्मशानके शून्याकारी नदीतीरे महायक्षेशकण्यका सदा मा वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणि अस्यापि स्मरणादेव राजत्वं लभयेच्च रादा पञ्चवर्षसहत्राणि स्थिरो भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धवाप्नोति महाकवचपाठतः यक्षणीकुलविद्या च समाजातितसिद्धता मा प्राप्ति सुखं सिद्धिं फलं लभेद पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता जपे लक्षमन्त्र लक्ष्यमन्त्रा विष्टसिद्धिं लभेऽन्यषे भार्या भवति सा देवी महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा इति श्री बृहदा महातंत्रे श्रीमद्दुन्मत भैरवी भैरव संवाद यक्षिणीनायिका कवचं संपूर्ण ओम श्री यक्षिणी श्री श्री देवता श्रीगर्ग ऋषि अनद्रीयक्षिणीदेवतास पाठे विनियोगः गर्गर्षये नमः शिशे गायत्री छन्दसे नमामुखे यक्षिणी देवताये देवतायेन साक्षात् साक्षात्सिद्धि समृद्ध्यर्थे पाठे विनियो नमः सर्वाङ्गे श्री उन्मत्तभैरवभुवाच शृणु कल्यामि ममत्वाक्यं कवचं देवदुर्लभ यक्षिणी नायिकां तु सङ्क्षेपासिद्धिदायकं ज्ञानमात्रेण देवेशे सिद्धिमापोभिवश्चनम् यक्षिणे यक्षिणीसमजात्म्यादि सिद्धिर्भवति सर्वदा शिरो मे यक्षणे पातु ललाटं यक्षकन्यका मुखं श्रीधनदा पातु करुणो मे कुलनायिका चक्षुषे वरदा पातु नासिकायां भक्तवत्सला केशागम् पिङ्गला पातु धनधा श्रीमहेश्वरी स्कन्धोकुलालता पातु गलं मे कमलालना किरितानि सदा पातु जटेश्वरे जटेश्वरी विकृता सदा पातु महावज्रप्रिया मम अस्त्राहस्ता पातु नित्यं पृष्ठमुदरदेशका भीरुण्डा देवी हृदयम् पातु सर्वदा अलङ्कारान्विता पातु नितम्बास्थलं दया धर्मिकागृह्यदे मेषे पादयुग्मं सराङ्गणा शून्यागारे सदा पातु स्वरूपिणी निष्कलङ्का सदा पातु चुबुकात्फलितं तनो प्रान्तरेधनदा पातु निजबीजं प्रकाशिनि लक्ष्मीबीजात्मिका पातु खड्गं हस्तास्मशानिके शून्यागारे नदीतीरे महायक्षेशकण्यका सदा मा वरदाख्यामे सर्वाङ्गं पातु मोहिनि महासङ्कटमध्येतु सङ्ग्रामे रिपुसञ्जये क्रोधरूपासदा पातु महादेवनिषेविका सर्वत्र सर्वदा पातु भवानीकुलदायिका इत्येतत्कवचं देवि महायक्षिणि प्रीतिवम् अस्यापि स्मरणा देव राजत्वं लभये च राद भवति भूतले वेदज्ञानी सर्वशास्त्रा वेता भवति निश्चितम् अरण्ये सिन्धमाप्नोति महाकवचपाठतः यक्षणीकुलविद्या च समाजातितसिद्धता मा प्राप्ति सुखं सिद्धिं फलं लभेदा पठित्वा धारयित्वा च निर्जयेरण्यमन्तरे सिता जपे लक्षमन्त्रा निष्टसिद्धिं लभेऽन्निषे भार्या भवति सा देवी महाकवचपाठतः ग्रहणादेव सिद्धिः स्यात् नात्रकार्याविचारणा इति श्रीबृहदडामरतन्त्रे महातन्त्रे श्रीमद्गुन्मतभैरवी भैरवसंवादे यक्षिणी नायिका कवचं सम्पूर्णा